वंदे गुरुणां चरणारविन्दे संदर्शितस्वात्मसुखावबोधे जनस्य ये जांगलिकायमाने संसारहालाहलमोहशान्त्यै सदाशिवोक्तानि सपादलक्ष लयावधानानि च सन्ति लोके नादानुसन्धानसमाधिमेकं मन्यामहे मान्यतमं लयानां सरे च पूरैरनिलस्य कुम्भैः सर्वासु नाडीषु विशोधितासु अनाहताख्यो बहुभिः प्रकारैः अन्तः प्रवर्तेत सदा निनादः नादानुसन्धान नमोऽस्तु तुभ्यं त्वां साधनं तत्त्वपदस्य जाने भवत्प्रसादात् पवनेन साकं विलीयते विष्णुपदे मनो मे जालन्थरूड्याणनमूलबन्धान् जल्पन्ति कण्ठोदरपायुमूलान् बन्धत्रयेऽस्मिन् परिचीयमाने बन्धः कुतो दारुणकालपाशात् ओड्याणजालन्धरमूलबन्धैः उन्निद्रिताया मुरगाङ्गनायां प्रत्यङ्मुखत्वात् प्रविशन् सुषुम्नां गमागमौ मुञ्चति गन्धवाहः उत्थापिताधारहुताशनोल्कैः आकुञ्चनैश्वदपानवायोः सन्तापिताच्चन्द्रमसः पतन्तीम् पीयूषधारां पिबतीह धन्यः बन्धत्रयाभ्यासविपाकजातां विवर्जिताम्रेचकपूरकाभ्यां विशोषयन्तीं विषयप्रवालम् विद्यां भजे केवलकुम्भरूपाम् अनाहते चेतसि सावधानैः अभ्यासशूरैरनुभूयमाना संस्तम्भितश्वासमनः प्रचारा सा जृम्भते केवलकुम्भकश्रीः सहस्रशः सन्तु हठेषु कुम्भाः सम्भाव्यते केवलकुम्भ एव कुम्भोत्तमे यत्र तुरे च पूरौ प्राणस्य न प्राकृतवैकृताख्यौ त्रिकूटनां निस्तिमितेऽन्तरङ्गे खेस्तम्भिते केवलकुम्भकेन प्राणानि लोभानुशशाङ्कनाड्यौ विहाय सद्यो विलयं प्रयाति प्रत्याहृतः केवलकुम्भकेन
प्रबुद्ध कुंडल्युपभुक्त शेष प्राण प्रतीचीन पथेन मंदम विलीयते विष्णुपदांतराले निरंकुशानां श्वसनोद्गमानां निरोधनैः केवलकुम्भकाख्यैः उदेति सर्वेन्द्रियवृत्तिशून्यो मरुल्लयः कोऽपि महामतीनाम् न दृष्टिलक्ष्याणि न चित्तबन्धो न देशकालो न च वायुरोधः न धारणाध्यानपरिश्रमो वा समेधमाने सति राजयोगे अशेषदृश्योज्झितदृङ्मयानाम् अवस्थितानामिह राजयोगे न जागरो नापि सुषुप्तिभावो न जीवितन्नो मरणं विचित्रम् अहं ममत्वाद्व्यपहाय सर्वं श्रीराजयोगे स्थिरमानसानां न दृष्टृता नास्ति च दृश्यभावः साजृम्भते केवलसंविदेव नेत्रे ययोन्मेषनिमेषशून्ये वायुर्यया वर्जितरे च पूरः मनश्च सङ्कल्पविकल्पशून्यम् मनोन्मनीषा मयि सन्निधत्ताम् चित्तेन्द्रियाणां चिरनिग्रहेण श्वास प्रचारे शमितेयमीन्द्राः निवातदीपा इव निश्चलाङ्गाः मनोन्मनीमग्नधियो भवन्ति उन्मन्यवस्थाधिगमाय विद्वन् उपायमेकं तव निर्दिशामः पश्यन्नुदासीनतया प्रपञ्चम् सङ्कल्पमुन्मूलय सावधानः प्रसह्य सङ्कल्पपरम्पराणाम् संभेदने संतत सावधानम् आलम्बनाशादपचीयमानम् शनैः शनैः शान्तिमुपैति चेतः निःश्वासलोपैर्निभृतैः शरीरैः नेत्राम्बुजैरर्धनिमीलितैश्च आविर्भवन्ती ममनस्कमुद्राम् आलोकयामो मुनिपुङ्गवानाम् अमीयमीन्द्राः सहजामनस्कात् अहं ममत्वे शिथिलायमाने मनोतिकं मारुतवृत्तिशून्यम् गच्छन्ति भावं गगनावशेषम् निवर्तयन्तीं निखिलेन्द्रियाणि प्रवर्तयन्तीं परमात्मयोगम्
संविन्मयीं तां सहजामनस्का कदा गमिष्यामि गतान्यभावः प्रत्यग्विमर्श्यातिशयेन पुंसाम् प्राचीनगन्थेषु पलायितेषु प्रादुर्भवेत् काचिदजाड्यनिद्रा प्रपञ्चचिन्तां परिवर्जयन्ती विच्छिन्नसङ्कल्पविकल्पमूले निःशेषनिर्मूलितकर्मजाले निरन्तराभ्यासनितान्तभद्रा सा जृम्भते योगिनि योगनिद्रा विश्रान्तिमासाद्य तुरीयतल्पे विश्वाद्यवस्था त्रितयोपरिस्थे संविन्मयीं कामपि सर्वकालम् निद्रां सखे निर्विशनिर्विकल्पां प्रकाशमाने परमात्मभानौ नश्यत्य विद्यातिमिरे समस्ते अहो बुधा निर्मलदृष्टयोऽपि किञ्चिन्न पश्यन्ति जगत्समग्रम् सिद्धिं तथा विधमनो विलयां समाधौ श्रीशैलशङ्गकुहरेषु कदोपलप्स्ये गात्रं यदा मम लताः परिवेष्टयन्ति कर्णे यदा विरचयन्ति खगाश्च नीडाम् विचरतु मतिरेषा निर्विकल्पे समाधौ कुचकलशयुगे वा कर्णसारे क्षणानां चरतु जडमते वा सज्जनानां मते वा मतिकृतगुणदोषा मां विभुं न स्पृशन्ति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ योगतारावली सम्पूर्णा।